सर्वेषां परमात्मा च सच्चिदानन्दरूपदृक् ब्रह्मादयश्च तस्यां शस्तस्यां शश्च महाविराट् तस्यां शश्च विराट् क्षुद्रः सैवेयं प्रकृतिपरा तस्य सकाशात् सञ्जातो यर्धनारीश्वरस्ततः सैव कृष्णो द्विधा भूतो द्विभुजश्च चतुर्भुजः चतुर्भुजश्च वैकुंठे गोलोके द्विभुज स्वयं ब्रह्मादि तृणपर्यन्तं सर्वं प्राकृतिकं भवेत् यद्यत् यद्यत्प्राकृतिकं सृष्टं सर्वं नश्वरमेव च विदं सृष्टिहेतुं सत्यं नित्यं सनातनं स्वेचामयं परं ब्रह्म निर्गुणं प्रकृते परं निरुपाधिनिराकारं भक्तानुग्रह कातरं करोति ब्रह्मा ब्रह्माण्डं यज्ञानात् कमलोद्भवः शिवो मृत्युञ्जयश्चैव संहर्ता सर्वसत्त्ववित् यज्ञानाद्यस्य तपसा सर्वेशस्तु तपो महान् महाविभूतियुक्तश्च सर्वज्ञ सर्वदर्शनः सर्वव्यापी सर्वपाता प्रदाता सर्वसम्पदां विष्णुः सर्वेश्वरः श्रीमान् यद्भक्त्या यस्य सेवया महामाया च प्रकृतिः सर्वशक्तिमहीश्वरी सैव प्रोक्ता भगवती सच्चिदानन्दरूपिणी यज्ञानाद्यस्य तपसा यद्भक्त्या यस्य सेवया सावित्री देवमाता च वेदाधिष्ठातृदेवता पूज्या द्विजानां वेदज्ञा यज् क्या सेवया सर्वेद्याधिदेवी सा पूजा च विदोषां परा यत्सेवया यत्तपसा सर्व विश्वे शुभोजिता सर्वग्रामाधिदेवी सा सर्वसंपत्प्रदायिनी सर्वेश्वरी सर्ववन्द्या सर्वेषां पुत्रदायिनी सर्वस्तुता च सर्वज्ञा सर्वदुर्गार्तिनाशिनी कृष्णवामांसम्भूता कृष्णप्राणादिदेवता कृष्णप्राणादिका प्रेम्णा राधिका धिकाशक्तिसेवया सर्वाधिकं च रूपं च सौभाग्यं मानगौरवे कृष्णवक्षस्थलस्थानं पत्नीत्वे प्रापसेवया सा पूर्वं शतशृङ्गे च पर्वते दिव्यवर्षसहस्रम् च पतिम् प्राप्त्यर्थमेव च जाते शक्तिप्रसादे तु दृष्ट्वा चन्द्र कृष्णो वक्षस्थले कृत्वा रुरोधकृपया विभुः वरं तस्यैदनुसारम् सर्वेषामपि दुर्लभम् मम वक्षस्थले तिष्ठ मम भक्ता च शाश्वती सौभाग्येन च मानेन प्रेम्नाथो गौरवेण च त्वं मे श्रेष्ठा च ज्येष्ठा च प्रेयसी सर्वयोषितां वरिष्ठा च गरिष्ठा च संस्तुतापूजिता मया सततं तव साध्योऽहं वश्यश्च प्राणवल्लभे इत्युक्त्वा च जगन्नाथश्चकारलनां ततः सपत्नीरहितां तां च चकारप्राणवल्लभाम् अन्याया पूजिताशक्तिसेवया ता देव्यः पूजिता शक्तिसेवया तपस्तु यादृशं यासां मुने दिव्यवर्षसहस्रं च तपस्तप्त्वा हिमाचले दुर्गा च तत्पदं ध्यात्वा सर्वपूज्या भभूवः सरस्वती तपस्तप्त्वा पर्वते गन्धमागने लक्षवर्षं च दिव्यं च सर्ववन्द्या भभूवसा लक्ष्मीर्युगशतं दिव्यं तपस्तप्त्वा च पुष्करे सर्वसंपत्प्रदात्री च जाता देवी देवीनिषेवणात् चावित्रीमलये तप्त्वा पूज्या वन्द्या बभूवसा सहस्रं च दिव्यं ध्यात्वा च तत्पदं शतमन्वन्तरं तप्तं शङ्करेण पुरा विभो शतमन्वन्तरं चेदं ब्रह्माशक्तिं जजापः शतमन्वन्तरं विष्णो तप तप्त्वा पाता बभूवः दशमन्वन्तरं तप्त्वा श्रीकृष्णपरमं तपः गोलोकं प्राप्तवान् दिव्यम् मोदतेद्या दशमन्वंतरम धर्मस्वा वै भक्ति संयुक्त सर्व्राणसर्वूज्यधारो बूवस तपसा सर्वे देवाश्च पूजिता मुनयो मनवो भूपा ब्राह्मणाश्चैव पूजिताः एवं ते कथितं सर्वं पुराणं स यथागमं गुरुवक्त्राद्यथा ज्ञातं किं भूय श्रोतुमिच्छसि इति श्रीमद्देवी महापुराणे अष्टादशसहस्र्यां संहितायां नवमस्कन्दे नारायण नारदसंवादे कलिमाहात्म्यवर्णनं नामाष्टमोऽध्यायः